हरिः ओम् नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। वयं परिचयात्मकं गतसप्ताहे श्रुतवन्तः यत् श्री अरविन्दस्य दी मदर इति आङ्ग्लपुस्तकस्य अनुवादं पश्यामः इति। एवम् अनुवादकर्तुः विषये सर्वमपि वयं गतमेलने चिन्तितवन्तः। एकं तस्माभिः स्मर्तव्यं, प्रथमं श्री अरविन्दस्य योगस्य तत्त्वं सः महोदयः वदन् अस्ति इति। तत् किमिति साधकः एतत् वयं किमर्थं स्वीकृतवन्तः? प्रायः अत्यधिकं श्री अरविन्दस्य पुस्तकानि वा प्रायः सर्वाणि अपि किमपि तत्र केवलं लेखनीयमिति सः किमपि न लिखन् आसीत् इति। तस्य अनुभवाः एव सर्वेपि। अतः अत्रापि तस्य तेन कृतयोगस्य विषये एव अत्र उक्तम् आसीत्। एतत् अस्माकं किमर्थम् इत्युक्ते, वयं यदि साधकाः भवितुम् इच्छामः, वयं यदि आध्यात्मिकमार्गे गन्तुम् इच्छामः, वयं तत्र पर्फेक्ट् ह्यूमन् बीयिङ्ग् इति यदि भवितुम् इच्छामः, तर्हि एतस्य ज्ञानम् आवश्यकमिति विचिन्त्य वयम् एतत् पठन्तः स्मः। द्वे एव ते शक्ति ये परस्परयोगेन अस्मत्प्रयासस्य लक्ष्यभूतं सुमहत् सुदुष्करं च कार्यं साधयितुं समर्थे। इत्युक्ते शक्तिद्वयम् अस्माकं लक्ष्यभूतं किमपि साधयितुम् आवश्यकम् इति वदति। के ते इत्युक्ते, तत्र एका अविचला अविच्छिन्ना च अभीप्सा या अधस्तः समाह्वयति, अपरा च ऊर्ध्वतः अवतरन्ती परमा भगवत्कृपा या तस्याः प्रत्युत्तरं ददाति। तत्र अस्माकं लक्ष्यं तत्र साधितुम्, अस्माकं ध्येय प्राप्तये तत्र शक्तिद्वयस्य आवश्यकता भवति इति। तत्र एकं तु अधस्तः वयम् आह्वयामः, अस्माकम् अभीप्सा, इच्छा, वाञ्छा। उपरितः भगवतः अनुग्रहः। एतद्द्वयं मिलति चेदेव कार्यसिद्धिः। तत् कथं करणीयम् इति अत्र द्वयमपि अग्रे वदति। परम्परेयं भगवत्कृपा सत्यस्य प्रकाशस्य च अवस्थासु एव स्वकार्यं करिष्यति। ग्रेस् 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 इति वयं यत् वदामः, ई भगवत्कृपा यदस्ति तत् यत्र सत्यं प्रकाशः द्वयमपि भवति, तत्रैव तत् कार्यं करोति। असत्यम् अज्ञानं च तस्यां या अवस्था आरोपयतः तासु सा निजकार्यं न करिष्यति। असत्यस्थाने एतद् भगवत्कृपा न भवति। किमर्थं न भवति इत्युक्ते, यदि तथा भवति तर्हि सा सत्यस्य अभियाचनाः प्रति नता स्यात्। तर्हि इत्युक्ते असत्यस्य अभियाचनाः प्रति
नता स्यात् तर्हि निज उद्देश्यं स्वयमेव विहन्यात्। यदि असत्यं यदि अधस्तः या अभिप्सा अस्ति, अभिप्सा यदि असत्य प्रेरिता स्यात्, तत्र यदि भगवत्कृपा कार्यं करोति तर्हि तस्याः निज उद्देश्यस्य एव तस्याः तत्र उपस्थितेः एव तत्र लोपः भविष्यति, तस्य नाशः भविष्यति। अतः भगवत्कृपा आवश्यकी चेत् अधस्तः अस्माकम् आह्वानं वयं तु तत् अनिवार्यम् एव इति एव परिचयात्मकं वयम् इदानीं दृष्टवन्तः। तत् इतोपि कथं साधनीयमिति अग्रे पश्यामः। एवमेव मन्दं प्रचलति, सावधानं शृण्वन्तु, एतत् सर्वमपि स्वजीवने आनेतुं प्रयत्नं कुर्वन्तु इति प्रार्थये। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।